श्रीदत्तात्रेयशरणाष्ट दत्तात्रेया दत्ता तव शरणं दत्तनाथा तव शरणं त्रिगुणात्मका त्रिगुणातीता त्रिभुवनपालक तव शरणं शाश्वतमूर्ते तव शरणं श्यामसुन्दरा तव शरणं शेषाभरणा शेषभूषणा शेषशायि तव शरणं भुज जयतीवर तव शरणं दण्डकमण्डलुगदा पद्मकरशङ्खचक्रधर तव शरणं करुणानिधे तव शरणं करुणासागर तव शरणं श्रीपाद श्रीवल्लभगुरुवरग्रुसिंहसरस्वती तव शरणं श्रीगुरुनाथ तव शरणं सद्गुरुनाथ तव शरणम् भक्तवत्सला तव शरणं कृपामूर्ते तव शरणं कृपासागरा तव शरणं कृपाकटाक्षा कृपावलोकनकृपानिधे प्रभु तव शरणं कालान्तका तव शरणं कालनाशका तव शरणं पूर्णानन्दा पूर्णपरेशा पुराणपुरुषात् तव शरणं जगत्पालका जगदाधीशा जगदुद्धारा तव शरणम् अखिलान्तरा तव शरणम् अखिलेश्वरा तव शरणं भक्तप्रिया वज्रपञ्जरा प्रसन्नभक्ता तव शरणं दिगम्बरा तव शरणं दीनदयाघण तव शरणं दीनानाथा दीनदयाळा दीनोद्धारा तव ब्रह्मानन्दा ब्रह्मसनातन ब्रह्ममोहणात् तव शरणं विश्वात्मका तव शरणं विश्वरक्षका तव शरणं विश्वम्भरा विश्वजीवना विश्वपरात्मर तव शरणं विघ्नातका तव शरणं विघ्ननाशका तव शरणं प्रणवातीतप्रेमवर्धना प्रकाशमूर्ते तव शरणम् यका तव शरणम् नित्य निराकारा निराधारा तव शरणं चिन्दनमूर्ते तव शरणं चिदाकारा तव शरणम् चिदात्मरूपा चिदानचित् चीद सुखकन्दा तव शरणम् अनादिमूर्ते तव शरणम् अखिलावतारा तव शरणम् अनन्तकोटिब्रह्माण्डनायक ब्रह्माण्ड अघटितघटना तव शरणम् तव शरणं भक्तनुग्रहभक्तिप्रिया पतितो द्वा